हिरण्याक्षं तावत् वरद भवदन्वेषणपरं चरन्तं सांवर्ते पयसि निजजङ्घा परिमिते भवद्भक्तो गत्वा कपटपटुधीर्नारदमुनिः शनैरुचे नन्दन् दनुजमपि निन्दं स्तव बलम् समायावी विष्णुः हरति भवदीयां वसुमतीं प्रभो कष्टं कष्टं किमिदमिति तेनाभिगतितः नदन् क्वासौ इति स मुनिना दर्शितपथो भवन्तं सम्प्रापत् धरणिधरमुद्यन्तमुदकात् अहो आरण्योऽयं मृग इति हसन्तं बहुतरैः दुरुक्तैर्विद्यन्तं दितिसुतमवज्ञाय भगवन् महीं दृष्ट्वा दंष्ट्रा शिरसि चकितां स्वेन महसा पयोधावाधाय प्रसभमुदयुङ्क्ता मृधविधौ कदा पाणौ दैत्ये त्वमपि हि गृहीतोन्नतगदो नियुद्धेन क्रीडन् घटघटरवोत्कुष्ठवियता रणालोकौत्सुक्यान् मिलति सुरसङ्घे द्रुतममुं निरुन्ध्यासन्ध्यातः प्रथममिति दात्रा जगदिशे गदोन्मर्त्ये तस्मिन् तव खलु गदायां दितिभुवो गदाघातात् भूमौ झटिति पतितायामहबो मृदुस्मेरास्यस्त्वं तनुजकुलनिर्मूलनचनं महाचक्रं स्मृत्वा करभुवि दधानो रुरुचिषे ततः शूलं कालप्रतिमरुषि दैत्ये विसृजति त्वयिच्छिन्दत्येन करकलितचक्रप्रहरणात् समारुष्टो मुष्ट्या स खलु विदुतं स्त्वां समतनोत् गलन्माये मायाः त्वयि किल जगन्मोहनकरी भवच्चक्रज्योतिष्कणलवनिपातेन विधुते ततो मायाचक्रे विततघनरोषान्धमनसम् गरिष्ठाभिर्मुष्टिप्रहृतिभिरपि नन्तमसुरं कराग्रेण स्वेन श्रवणपदमूले निरवधिः महाकायः सोऽयं तव करसरोजप्रमथितो गलद्रक्तो वक्त्रात् अपतदृशिभिः श्लाघितहतिः तथा त्वामुत्तामप्रमदपरविद्योतिहृदयाः मुनीन्द्रासान्द्राभिः स्तुतिभिरनुवन्नध्वरतनुम् त्वयि रोमस्वपि कुशगणचक्षुषि घृतं चतुर्होतारोऽङ्घ्रौ सृगविवदने चोदर इडा ग्रहा जिह्वायां ते परपुरुषकर्णे च चमसाः विभो सोमो वीर्यं वरदगलदेशे प्युपसदः मुनीन्द्रैरित्यादिस्तवनमुखरैर्मोदितमनाः महीयस्या मूर्त्या विमलतरकीर्त्या च विलसन् स्वदिष्ण्यं सम्प्राप्तः सुखरसविहारी मधुरिपो निरुन्ध्यारोगं मे सकलमपि वाता लयपते।